From which sentence? परिद्यावा पृथिवी यन्ति सद्यः परिलोकान् परिदिशः परिशुभः ऋतस्य तन्तुं विततं विचिर्त्य तदपश्यत् तदभवत् प्रजासु. That one's from Shri Hayagrivaaya Namaha. Shri Gurubhyo Namaha. Hari Om. Parityalokan. परित्यलोकान् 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 Parityabhutani. परित्यभूतानि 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 Parityalokan. Parityabhutani. परित्यलोकान् परित्यभूतानि Yes. परित्यलोकान् परित्यभूतानि परित्यलोकान् परित्यभूतानि Parityasarvaah. परित्यसर्वाः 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 Parityabhutani parityasarvaah. परित्यभूतानि परित्यसर्वाः परित्यभूतानि परित्यसर्वाः परित्यभूतानि परित्यसर्वाः Parityalokan parityabhutani parityasarvaah. परित्यलोकान् परित्यभूतानि परित्यसर्वाः परित्यलोकान् परित्यभूतानि परित्यसर्वाः Sarvaah pradishah. सर्वाः प्रदिशः सर्वाः प्रदिशः सर्वाः प्रदिशः Pradisho dishascha. प्रदिशो दिशश्च प्रदिशो दिशश्च प्रदिशो दिशश्च Sarvaah pradisho dishascha. सर्वाः प्रदिशो दिशश्च सर्वाः प्रदिशो दिशश्च सर्वाः प्रदिशो दिशश्च Parityasarvaah pradisho dishascha. परीत्य सर्वाः प्रदिशो दिशश्च परीत्र सर्वाः प्रदिशो दिशश्च परीत्य सर्वाः प्रदिशो दिशश्च Parityalokan parityabhutani parityasarvaah pradisho dishascha. परीत्यलोकान् परीत्यभूतानि परीत्य सर्वाः प्रदिशो दिशश्च परीत्यलोकान्
परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च वहाँ ले जाओ परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः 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 प्रथमजा प्रजापतिः प्रथमजा प्रजापतिः प्रथमजा प्रजापतिः प्रथमजा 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 ऋतस्य प्रथमजारितस्य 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 प्रजापतिः प्रथमजा ऋतस्य प्रजापतिः प्रथमजारितस्य प्रजापतिः प्रथमजारितस्य प्रजापतिः प्रथमजारितस्य not re ru ऋतस्य ओके सर ऋतस्यात्मना ऋतस्यात्मनाः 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 आत्मना that's all आत्मनात् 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 yes आत्मनात्मानम् आत्मानम् listen to me आत्मनात्मानम् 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 प्रजापतिः ऋतस्यात्मनात्मानम् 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 आत्मानमभि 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 अभिसंबभूव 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 yes आत्मानमभिसंबभूव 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 ऋतस्यात्मनात्मानमभिसंबभूव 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 प्रजापतिः प्रथमजा ऋतस्य
ऋतस्यात्मनात्मानमभिसम्बभूव प्रजापतिः प्रथमजारितस्यात्मनात्मना प्रथमजा little space then ऋतस्यात्मा yes प्रजापतिः प्रथमजारितस्यात्मनात्मानमभिसम्बभूव प्रजापतिः प्रथमजारितस्यात्मनात्मानमभिसम्बभूव प्रजापतिः प्रथमजारितस्यात्मनात्मानमभिसम्बभूव प्रजापतिः प्रथमजा ऋतस्यात्मनात्मानमभिसम्बभूव प्रजापतिः प्रथमजारितस्यात्मनात्मानमभिसम्बभूव प्रजापतिः प्रथमजारितस्यात्मनात्मानमभिसम्बभूव प्रजापतिः प्रथमजारितस्यात्मनात्मानमभिसम्बभूव very good परित्य लोकान् परित्य भूतानि परित्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा ऋतस्यात्मनात्मानमभिसम्बभूव परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा ऋतस्यात्मनात्मानमभिसम्बभूव परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा ऋतस्यात्मनात्मानमभिसम्बभूव परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा ऋतस्यात्मनात्मानमभिसम्बभूव अभिसम्बभूव सदसस्पतिं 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 सदसस्पतिम् अद्भुतम् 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 सदसस्पतिमद्भुतम् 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 अद्भुतं प्रियम् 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 प्रियमिन्द्रस्य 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 इन्द्रस्य काम्यम् इन्द्रस्य काम्यम् इन्द्रस्य काम्यम् इन्द्रस्य काम्यम्
प्रियमिन्द्रस्य काम्यम् प्रियमिन्द्रस्य काम्यम् प्रियमिन्द्रस्य काम्यम् प्रियमिन्द्रस्य काम्यम् सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् सनिमेधा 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 मेधामया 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 मया शिषम् मया शिशं मया शिशं मया शिशं मेधामया शिषम् मेधामया शिशं मेधामया शिशं मेधामया शिशं सनिं मेधामया शिषम् सनिं मेधामया शिशं सनिं मेधामया शिशं सनिं मेधामया शिशम् सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् सनिं मेधामया शिषम् सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् सनिं मेधामया शिशं सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् सनिं मेधामया शिशं सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् सनिं मेधामया शिशम् परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा ऋतस्यात्मनात्मानमभिसम्बभूव सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् सनिं मेधामया शिषम् परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा ऋतस्यात्मनात्मानमभिसम्बभूव सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् सनिं मेधामया शिशं परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा ऋतस्यात्मनात्मानमभिसम्बभूव सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् सनिं मेधामया शिशं परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा ऋतस्यात्मनात्मानमभिसम्बभूव
सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् स निम्मेधामयाशिषम् With previous one. Paridyava. परिद्यावा पृथिवी यन्ति सद्यः परिद्यावा पृथिवी यन्ति सद्यः परिलोकान् परिदिशः परिसुवः ऋतस्य तन्तुं विततं विचिर्त्य तदपश्यत्तदभवत् प्रजासु परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा ऋतस्यात्मनात्मानमभिसम्बभूव सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् स निम्मेधामयाशिषम् परिद्यापा पृथिवी यन्ति सद्यः परिलोकान् परिदिशः परिसुवः ऋतस्य तन्तुं विततं विचिर्त्य तदपश्यत्तदभवत् प्रजासु परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा ऋतस्यात्मनात्मानमभिसम्बभूव सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् स निम्मेधामयाशिषम् Harihi Om. हरिः ओम Radhe Krishna. राधे कृष्ण स्वामी Yes, you can go for class. थैंक यू स्वामी